अतः मारतीस््रोत्र प्रारंभ भीमरूपी महारुद्रा मारुति वनारी अंजनी दूता प्रभंजना महाबली प्राणदाता सकला उठवी बड़े सौख्यकारी दुख खारिदूतवैष्णवगायकां दीननाथा हरिरूपा सुन्दरा जगदन्तरां पातालदेवता हन्ता भव्यसिन्दुरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातनाम् पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुणे कालाग्निकालरुद्राग्निदेखता कापतिभये ब्रह्माण्डे नेनो आवाणे दन्तपङ्कति नेत्राग्नी चालिल्या ज्वाला भृगुटी ताठिला बळे, पुच्छते मुरडिले माथा किरटि कुण्डले बरी कटी कासोटी घण्टा किंकिणी नागरा ठकारे पर्वता ऐसा नेट काडपतु पाहता मोठे महाविद्युल्लते परि कोटि च उत्तरे कडे, उत्तरेकरे मन्द्राद्रिसारिका द्रोणु क्रोधे उत्पाटिला आणिला आगति नेला गेला मनोगति मनासी टाकिले मागे गतिसी तुलना नसे अणुपासोणी ब्रह्मांडा एवडा होत जातसे तयासी सी तुलना कोठे मंदार धाकुटे ब्रह्मांडा भोते वेडे वज्रपुच्छे करू शके तयासि तुलनाकै पाहतानसे पहता देखिले डोळा ग्रासिले सूर्यमण्डलां वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुरुद्धि पुत्रपुत्र समग्रही पावतीरूपविद्यादि श्रोत्रपाठे करो भूतप्रेतसम्बन्धादिरोगव्याधिसमस्तै नासति तुटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्ध्राश्लोकी लाभली शोभलीबरीं दृढदेहो निसन्देहो सङ्ख्याचन्द्रकलागुणे रामदासी अग्रगणु कपि कुळासी रामरूपे अन्तरात्मा दर्शने दोषे न सति इति श्रीरामदासकृतं सङ्कटनिरसनं मार्तिस्तोत्रं सम्पूर्णम्